ಅತಿಬಲದಿದಿಸುತ ಹೃದಯ ವಿಭೇದನ ಜಯ ನೃಹರೇ ಅಮಲ ಭವ ಮಮ ಶರಣಂ ಶುಭತಮ ಕಥಾಶಯ ಪರಮ ಸದೋದಿತ ಜಗದೇಕ ಕಾರಣ ಜಗದೇಕ ಕಾರಣ ರಾಮ ರಮ ರಮಣ ಜಗದೇಕ ಕಾರಣ ರಾಮ ರಮ ರಮಣ. ತಂಡ ತಂಡದ ಹಿಂಡು ದೈವ ಪ್ರಚಂಡ ರಿಪುಗಂಡ ಉದ್ದಂಡ ನರಸಿಂಹನ ಕಂಡೇನಾ ನರಸಿಂಹನ ಕಂಡೇನಾ ನರಸಿಂಹನ ಕಂಡೇನ ತಂಡ ತಂಡದ ಹಿಂಡು ದೈವ ಪ್ರಚಂಡ ರಿಪುಗಂಡ ಉದ್ದಂಡ ನರಸಿಂಹನ ಕಂಡೇನಾ ನರಸಿಂಹನ ಕಂಡೇನಾ ನರಸಿಂಹನ. ಗುಡಿಸಿ ಕಂಬದಲ್ಲಿ ಧಡ ಧಡ ಸಿಡಿಲು ಸಿಡಿಯೇ ಕಿಡಿ ಕಿಡಿಸೆ ನುಡಿಯಡಗಲೊಡನೆ ಮುಡಿ ವಿಡಿದು ಗುಡು ಗುಡಿಸಿ ಕಂಬದಲ್ಲಿ ಧಡ ಧಡ ಸಿಡಿಲು ಸಿಡಿಯೇ ಕಿಡಿ ಕಿಡಿಸೆ ನುಡಿಯಡಗಲೊಡನೆ ಮುಡಿಯೇ ವಿಡಿದು ಗಡಗಡನೆ ನಡು ನಡುಗೆ ಗುಡುಗುಡಿಸಿ ಸಭೆ ಬೆದರೆ ಹಿಡಿ ಹಿಡಿದು ಹಿರಣ್ಯಕನ ತೊಡೆ ಮೇಲೆ ಕೆಡಹಿದನ ಗಡಗಡನೆ ನಡು ನಡುಗೆ ಗುಡುಗುಡಿಸಿ ಸಭೆ ಬೆದರೆ ಹಿಡಿ ಹಿಡಿದು ಹಿರಣ್ಯಕನ ತೊಡೆ ಮೇಲೆ ಕೆಡಹಿದನ ಕಂಡೆ ನಾ ತಂಡ ತಂಡದ ಹಿಂಡು ದೈವ ಪ್ರಚಂಡ ರಿಪುಗಂಡ ಉದ್ದಂಡ ನರಸಿಂಹನ ಕಂಡೇನಾ ನರಸಿಂಹನ ಕಂಡೇನಾ ನರಸಿಂಹನ. ಪುರದೋಳಪ್ಪಳಿಸಿ ಅರಿಬಸಿರ ಸರಸರನೆ ಸೀಳಿ ಪರಿಪರಿಯಲಿ ಚರ್ಮ ಎಳೆ ಎಳೆದು ಎಲುಬು ನರ ಪುರದೋಳಪ್ಪಳಿಸಿ ಅರಿಬಸಿರ ಸರಸರನೆ ಸೀಳಿ ಪರಿಪರಿಯಲಿ ಚರ್ಮ ಎಳೆ ಎಳೆದು ಎಲುಬು ನರ ನರಗಳನ್ನು ತೆಗೆದು ನಿರ್ಗಳಿತ ಶೋಣಿತ ಸುರಿಯೇ ಹರಿಹರಿದು ಕರುಳುಗಳ ಕೊರಕೊರಳೋಳಿಟ್ಟವನ ನರಗಳನ್ನು ತೆಗೆದು ನಿರ್ಗಳಿತ ಶೋಣಿತ ಸುರಿಯೇ ಹರಿಹರಿದು ಕರುಳುಗಳ ಕೊರಕೊರಳೋಳಿಟ್ಟವನ ಕಂಡೇನ ತಂಡ ತಂಡದ ಹಿಂಡು ದೈವ ಪ್ರಚಂಡ ರಿಪುಗಂಡ ಉದ್ದಂಡ ನರಸಿಂಹನ ಕಂಡೇನಾ
ಸುರಜನರು ಹಾಯನಲು ಸುರರು ಹೂಮಳೆಗೆರೆಯೇ ತರತರದ ವಾದ್ಯಗಳ ಸಂಭ್ರಮಗಳಿಂದ ಪುರಜನರು ಹಾಯನಲು ಸುರರು ಹೂಮಳೆಗೆರೆಯೇ ತರತರದ ವಾದ್ಯಗಳ ಸಂಭ್ರಮಗಳಿಂದ ಹರಿಹರಿ ಶರಣೆಂದು ಸ್ತುತಿಸಿ ಶಿಶು ಮೊರೆ ಇಡುವ ಕರುಣಾಳು ಕಾಗಿ ನೆಲೆಯಾದಿ ಕೇಶವನ ಹರಿಹರಿ ಶರಣೆಂದು ಸ್ತುತಿಸಿ ಶಿಶು ಮೊರೆ ಇಡುವ ಕರುಣಾಳು ಕಾಗಿ ನೆಲೆಯಾದಿ ಕೇಶವನ ಕಂಡೇನ ತಂಡದ ಹಿಂಡು ದೈವ ಪ್ರಚಂಡ ರಿಪುಗಂಡ ಉದ್ದಂಡ ನರಸಿಂಹನ ಕಂಡೇನಾ ನರಸಿಂಹನ ಕಂಡೇನಾ ನರಸಿಂಹನ ಕಂಡೇನ ತಂಡದ ಹಿಂಡು ದೈವ ಪ್ರಚಂಡ ರಿಪುಗಂಡ ಉದ್ದಂಡ ನರಸಿಂಹನ ಕಂಡೇನಾ ನರಸಿಂಹನ ಕಂಡೇನಾ ನರಸಿಂಹನ ನರಸಿಂಹನ ನರಸಿಂಹನ. ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ. ನಾರಾಯಣಾಯ ಪರಿಪೂರ್ಣಗುಣಾರ್ಣವಾಯ ವಿಶ್ವೋದಯಸ್ಥಿತಿಲಯೋನ್ನಿಯತಿಪ್ರದಾಯ ಜ್ಞಾನಪ್ರದಾಯ ವಿಬುಧಾಸುರಸೌಖ್ಯದುಃಖ ಸತ್ಕಾರಣಾಯ ವಿತತಾಯ ನಮೋ ನಮಸ್ತೆ. ಯೋऽन्तಃ ಪ್ರವಿಶ್ಯ ಮಮ ವಾಚಮಿಮಾಂ ಪ್ರಸೂಕ್ತಾಂ ಸಂಜೀವಯತ್ಯ ಕಿಲ ಶಕ್ತಿಧರಸ್ವಧಾಮ್ನಾ ಅನ್ಯಾಂಚ ಹಸ್ತಚರಣಶ್ರವಣತ್ವಕಾದೀನ್ ಪ್ರಾಣಾನ್ ನಮೋ ಭಗವತೆ ಪುರುಷಾಯ ತುಭ್ಯಂ. ಮಯಿ ಸ್ಥಿತೋ ಮದಂಗೇಷು ಸ್ವತಂತ್ರೋ ವ್ಯಾಪ್ತವಾನ್ ಹರಿಃ ಸ ವಿಷ್ಣುಶ್ಚಾಸ್ವತಂತ್ರಂ ಮಾಂ ಸ್ವೇಚ್ಛಯಾ ವರ್ಧಯತ್ಯಜಃ. ಸ್ವಾತ್ಮನಸ್ತಸ್ಯ ಪೂಜಾ ಸ್ಯುಃ मनोवाक्कायवृत्तयः ममैताः इति कर्तारम् उद्देश्यं च हरिं स्मरेत्. अशेषवाग्याद्यमलापकं त्रीनवं नवं स्पष्टसुवाक्प्रधायिनि ममैव जिह्वाग्रसुरं धनर्तकी भवप्रसन्ना वदने च मे श्रीः. प्रथमो हनुमान् नाम द्वितीयो भीम एव च पूर्णप्रज्ञस्तुतीयस्तु भगवत्कार्यसाधकः. धर्म विज्ञान वैराग्य परमैश्वर्यशालिनः आनन्दतीर्थ भगवत्पादान् वन्दे निरन्तरम्. भवति यदनुभावादेन मूकोऽपि वाग्मी जनमतिरपि जन्तुर्जायते प्राज्ञमौलिः. सकलवचनचेतो देवता भारती सा मम वचसि निदत्तां सन्निधिं मानसे च. नमोऽस्तु तात्विका देवाः विष्णुभक्तिपरायणाः धर्ममार्गे प्रेरयन्तु भवन्तः सर्व एव हि. नौमिनीयाय सुधादिकुज्जयमुनीन् श्रीपादराजसन्मनीन् व्यासार्यान् विविधागमाब्धिविहरान् श्रीवादिराजानपि वन्दे हंसवरान् रघूत्तमगुरून् वैरद्यवारान् निधीन् श्रीसत्यव्रतराघवेन्द्रमुनिपान् सद्बोधसध्यानपान् सत्याभिज्ञकराब्जोत्तान् पञ्चाशतव्रतपूजकान् सत्यप्रमोदतीर्थार्यान् नौमिनीयाय सुधारथान्. शास्त्रेषु पारदुष्वानं शास्त्रज्ञेषु च वत्सलं दीनभक्तोद्धारकरं सत्यात्मानं गुरुं भजे. पृथिवीमण्डलमध्यस्थाः पूर्णबोधमतानुगाः वैष्णवाः विष्णुहृदयाः तान् नमस्ते गुरून् मम. आपादमौलिपर्यन्तं गुरूणाम् आकृतिं स्मरेत् तेन विघ्नाः प्रणश्यन्ति सिद्ध्यन्ति च मनोरथाः. सत्यज्ञानसुखस्वरूपममलं क्षीराब्धिमध्यस्थलं योगारूढमतिप्रसन्नवदनं भूषासहस्रोज्ज्वलं. त्र्यक्षं चक्रपिनाकसाभयवरान् बिभ्राणमर्कच्छविं छत्रीभूतफणीन्द्रमिन्दुधवलं लक्ष्मीन्द्रसिंहं भजे. श्रीगुरुभ्यो नमः. सर्वेभ्यः स्वागतम्. अधुना अस्मिन् शुभे हरिवासरे नृहरिमाहात्म्यं श्रोतुम् अस्माकं सौभाग्यं लब्धमस्ति. सर्वादौ तम् उग्रं नरसिंहं भक्त्या प्रणम्य अद्य किञ्चित् संस्कृते भगवतः नृसिंहस्य माहात्म्यं शृण्मः, चिन्तयामः.
अत्र भगवान् नृसिंहस्य चिन्तनम् अधुना सर्वादौ सर्वेषाम् अपेक्षितं वर्तते। यतोहि भगवान् नरसिंहः किमर्थम् उपास्यः इति। यद्यपि सर्वेपि भगवद्रूपाः अभिन्नाः एव, सर्वेपि सर्वं दातुं शक्नुवन्ति। यथेच्छं यदिच्छामः तद्भक्त्या भगवान् अवश्यं ददाति। परन्तु शास्त्रे एकैकस्यापि रूपस्य एकैकं फलं विशेष्य उक्तमस्ति। तत् धृतनिवृत्तये इति। यदि नृसिंहम् उपासयामः तर्हि नरसिंहः अस्माकं पापानि, अस्माकं ये विषयाः अस्मान् पीडयन्ति तेभ्यः अस्मभ्यः निवृत्तिं ददाति। यद्रूपमुग्रपरिमर्दनभावशाली सञ्चिन्तनेन सकलाघविनाशकारी भूतश्वरग्रहसमुद्भवभीतिनाश सत्वं नृसिंहमयि देहि कृपावलोकम् इति प्रार्थयामः किल। यद्रूपमुग्रपरिमर्दनभावशाली सञ्चिन्तनेन सकलाघविनाशकारी। यदि भगवतः उग्रं रूपं यदि ध्यानं कुर्मः, रूपस्य ध्यानं कुर्मः, तेन सः भगवान् अस्मासु विद्यमान सर्वाण्यपि पापानि निवारयति। सञ्चिन्तनेन सकलाघविनाशकारी भूतश्वरग्रहसमुद्भवभीतिनाश। अस्माकं विशिष्य अस्मिन् काले, अधुनातन करोना काले अस्माकं बहु भीतिः अस्ति। किं जीवामो वा न वा, किं भविष्यति, अस्माकं बन्धूनां का स्थितिः, अस्माकं स्नेहितानां का स्थितिः इति वयं सर्वेपि बहु भीताः स्मः। अस्माकं नरसिंहस्य ध्यानं धैर्यं ददाति। भागवतं कथयति किल, क्षेमं विधास्यति स नो भगवान् त्यदीशः ततस्मदीयविमृशेन कियानि हार्थः। अस्माकं भगवान् सः नः क्षेमं विधास्यति। भगवान् अस्ति, अस्माकं क्षेमं द्रष्टुं भगवान् अस्ति, सः अवश्यम् अस्मभ्यः क्षेमं विधास्यति इति भगवान् भागवतम् अस्मभ्यः धैर्यं ददाति। तथैव नृसिंहस्य माहात्म्यं बहुधा वर्णितं वर्तते। अत्र विशिष्य नरसिंहपुराणे एका गाथा श्रूयते मार्कण्डेयस्य। मार्कण्डेय ऋषिः मार्कण्डेयमहाभाः सप्तकल्पान्तजीवन आयुरारोग्यमैश्वर्यं देहि मे नरपुङ्गवा इति यं प्रार्थयामः, अस्माकम् आयुवर्धनाय यं प्रार्थयामः, तादृशस्य तस्मै आयुः कः दत्तवान् इति नृसिंहपुराणं स्पष्टं वर्णयति। तत्र मार्कण्डेयः यदा सः अत्यन्तं बालः आसीत् तदानीं तस्य पितामहः मार्कण्डेयस्य पितामहस्य नाम भृगुर्षिः इति। सः एकवारं यदा मार्कण्डेयः अत्यन्तं बालः, एकेन ब्राह्मणेन उच्यते मार्कण्डेयस्य मृत्युः 12 वर्षानन्तरं मार्कण्डेयस्य मृत्युः भविष्यति इति एकेन ब्राह्मणेन मार्कण्डेयस्य मात्रे उच्यते। तत् श्रुत्वा तस्य पितरं कथयति। सः भृगर्षिः किं करोति, तस्मै एनम् आदिशति, मार्कण्डेयम् आदिशति। त्वं गत्वा विशिष्य नृसिंहस्य रुद्रान्तर्गत भारतीयमुख्यप्राणान्तर्गत नृसिंहस्य विशेष आराधनां कुरु, उपासनां कुरु इति त्वं ज्ञापयति। सः अत्यन्तं बालः, सः बालोऽपि न बालकः, अल्पार्थे कः प्रत्ययः इति। सः अत्यन्तबालकः। सः तुङ्गभद्रानद्याः तटे, तुङ्गभद्रानदी प्रसिद्धा अस्ति दक्षिणभारते, तस्याः तटे भद्रवटाख्यक्षेत्रे सः सर्वेपि भगवतः प्रतिष्ठां कृत्वा एकं वर्षं पूर्ण उपवासेन जलमप्यपीत्वा सः पूर्ण उपवासेन द्वादशाक्षरमन्त्रस्य जपं करोति, जपस्य अनुष्ठानं करोति। एवं भगवन्तं प्रत्यहं भक्त्या प्रार्थयन् सः 12 वर्षान् तावत् ज्ञापयति। तदानीम् एकवारं 12 वर्षाः जाताः, तस्य मृत्युः इति ब्राह्मणेन प्रागेव उक्तं, मृत्युभीतिः अस्ति, मृत्युः आगच्छति। तदानीं सर्वेपि यमकिङ्कराः किं कृतवन्तः, यतोहि तेषां तदेव कार्यं, यस्य आयुः जातः तं नीतुं सर्वेपि यमकिङ्कराः आगमिष्यन्ति। एवमेव सर्वेपि यमकिङ्कराः कीदृशाः, ते सर्वेपि बहु क्रूराः, ते सर्वेपि यमकिङ्कराः तस्य आयुः जातः इति स्वीकृत्य सर्वेपि आगताः, विष्णुदूताः आगताः, सर्वेपि यमदूताः आगताः। यदा ते आगत्य पश्यन्ति तत्र तेषाम् अपेक्षया प्रागेव
विष्णुदूताः वर्तन्ते। सर्वेपि ये वैष्णवाः दूताः भगवतः दूताः अस्माकं प्रभोः दूताः ते तत्र प्रागेव आगत्य स्थिताः सन्ति। तत्र सर्वेषामपि किं एते किमर्थमत्र सन्ति अस्माकमपेक्षया इतोपि उन्नताः सन्ति, अस्माकमपेक्षया इतोपि गम्भीराः सन्ति। तेषाम् आशरीरं शङ्खचक्रगदा पद्मधारिणः सर्वेपि भगवत्सदृशाः दृश्यन्ते। एते सर्वेपि विष्णुदूताः। एते दूताः अत्र आगताः किल इति ते न जानन्ति ते विष्णुदूताः इति यमकिङ्कराः। सर्वेपि यमकिङ्कराः तत्र समीपं गतवन्तः। विष्णुदूताः एतान् ताडयन्ति। यत्र न स्वामिनो नाम लोकनाथस्य शाङ्गिनः कोऽयमस्तत्र मृत्युर्वा कालः कालयतां वरः। ते वदन्ति किं यत्र वयं सर्वेपि स्मः यत्र न स्वामिनो नाम नरसिंह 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 इति प्रत्यहं श्रीपादाः अस्माकं कृते उपदिशन्ति। नरसिंहनामस्मरणं कुर्वन्तु, नरसिंहस्य स्तोत्रादीनां पारायणं कुर्वन्तु, नृसिंहजपा येषाम् अधिकारः अस्ति, येषाम् उपदेशो जातः ते सर्वेपि नरसिंहस्य जपं कुर्वन्तु इति श्रीपादाः वदन्ति किल। तदेव अत्र विष्णुदूतैः उच्यते। यत्र न स्वामिनो नाम यत्र अस्माकं स्वामिनः श्रीहरेः श्रीनृसिंहस्य नाम यत्र अस्ति कोऽयमस्तत्र मृत्युर्वा तत्र मृत्युः नास्ति, यमः नास्ति, कोऽपि नास्ति, यस्य कस्यापि प्रवेशः अत्र नास्ति। यत्र अस्माकं भगवतः नाम श्रूयते तत्र युष्माभिः नागन्तव्यम् इति विष्णुदूताः सर्वेपि ते आगतेभ्यः यमकिङ्करेभ्यः उक्त्वा तान् ततः गापयन्ति। ते भीत्या पलायन्ति च। अनन्तरं मृत्युः सर्वेपि यमकिङ्कराः गताः, परन्तु मृत्युः अस्ति किल। ते सर्वेपि चिन्तितवन्तः मनसि अस्तु वयं तु गच्छामः, परन्तु मृत्युः इत्युक्ते यमः नास्ति। सः कश्चन उन्नत अधिकारे विद्यमानः कश्चन यमस्य दूतः एव। सः यमदूतः सः मृत्युः आगत्य निकटेपि न गच्छति, तस्य सामीप्यमपि न प्राप्नोति। ततः प्रागेव बहु दूरे एव सः स्थित्वा सर्वानपि विष्णुदूतां दृष्ट्वा ततः दूरे एव अटति, समीपमपि न गच्छति। यतोहि विष्णुदूताः विद्यन्ते, विष्णोः दूताः विद्यन्ते इति मत्वा दृष्ट्वा सः बहु दूरादेव स्थित्वा प्रतीक्षां करोति। ते तमपि गापयन्ति। अनन्तरं सर्वेपि विष्णुदूताः मृत्युना साकं स मृत्युः विष्णुदूताः सर्वेपि यमलोकं गतवन्तः। तदानीं यमं पृच्छन्ति, किं स्वामिन् तवापेक्षया इतोपि कश्चन उन्नतः अस्ति वा, तवापेक्षया कश्चन अधिकारी अस्ति वा। एवं सर्वेपि गतवन्तः तत्र सर्वेपि केचन विष्णुदूताः इति दूताः तत्र स्थित्वा अस्माकमपेक्षया इतोपि सुबलिनः सन्ति, अस्माकम् अपेक्षया उन्नताः सन्ति, अस्माकम् अपेक्षया पराक्रमिणः सन्ति। ते के? ते केषां दूताः? ते कस्य दूताः? ते सर्वेपि ते किमर्थं अस्मान् गापितवन्तः इति एवं पृष्टे सति यमः कथयति, अरे ते सर्वेपि विष्णुदूताः, भगवतः नारायणस्य दूताः ते सर्वेपि। तत्र सर्वेपि आगताः किल, ते सर्वेपि तत्र भगवतः दूताः ये आगताः। मृत्युः अस्ति। यदा मृत्युः यमकिङ्कराः आगताः तदानीं सः अत्यन्तं बालः मार्कण्डेय ऋषिः। सः न जानाति कथं भगवन्तं स्तवीमि इति सः न जानाति। एवं किं करणीयं, यथा ध्रुवराजस्य चरित्रायाम् इतिहासे शृण्मः, यदा सोऽपि अत्यन्तं बालः उग्रं तपं तत्त्वा तस्य भगवतः प्रत्यक्षो जातः, परन्तु भगवान् आगतः अहं तं कथं स्तवीमि इति न जानाति। भगवान् तस्य हस्ते विद्यमान शङ्खस्य पाञ्चजन्यस्य स्पर्शे कारिते सति योऽन्तः प्रविश्य मम वाचमिमां प्रसूप्तां सञ्जीवयति कलशक्तिधरस्वधाम्ना अन्याञ्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। यथा तस्य ध्रुवराजस्य मुखात् बहिः श्लोकः आगतः, भगवतः स्तुतिः आगता। एवमेव मार्कण्डेयोऽपि लघुबालः न जानाति कथमहं भगवन्तं स्तवीमि इति, परन्तु तस्य ज्ञायते मृत्युः आगतः, यमकिङ्कराः आगताः, मया भगवान् मां रक्षयति, भगवद्दूताः मन्निकटे सन्ति। सः
मया प्रार्थनीयः, परन्तु कथं प्रार्थयामि अहं न जानामि। तदानीं साक्षात् नृसिंहः, क्षमासमुद्रः, परमदयालुः, भक्तवत्सलः सैव तस्य कर्णे एवं सैव स्तुत्वा स तस्यैव मुखेन स्तोत्रं करोति, सैव कर्णे कथयति कथं स्तोतव्यम् इति। पुनः तत्सर्वं स्तुत्यनन्तरं सैव बहु प्रसन्नो भूत्वा अनुगृह्णाति परमदयालुः। नारायणं सहस्राक्षं पद्मनाभं पुरातनं प्रपन्नोऽस्मि हृषीकेशं किं मे मृत्युः करिष्यति, किं मे मृत्युः करिष्यति। मार्कण्डेयस्य कीदृशः विश्वासः भगवति पश्यन्तु। किं मे मृत्युः करिष्यति, मे मृत्युं किं वा कर्तुं शक्नोति, अहं कस्य दासः, अहं कं प्रपन्नवान्, अहं स्वयं भगवन्तं प्रपन्नवान् अस्मि। साक्षात् भगवान् अस्ति मदपृष्ठतः। किं मे मृत्युः करिष्यति, गोविन्दं पुण्डरीकाक्षम् अनन्तमजमव्ययं केशवं प्रपन्नोऽस्मि, किं मे मृत्युः करिष्यति। तं गोविन्दं, तं पुण्डरीकाक्षं, पुण्डरीकवरदं, तम् अनन्तम् अजम् अव्ययम्। तत्र उच्यते नैव वयं यं प्रार्थयामः, उदाहरणार्थं पश्यन्तु, यस्य निकटे धनमस्ति तं वयं धनार्थं प्रार्थयामः, यस्य निकटे जनाः विद्यन्ते तं वयं जनार्थं प्रजायै प्रार्थयामः। मया अधुना किमर्थं प्रार्थ्यते, मृत्योः परिहारार्थम्, आयुः अभिवृद्ध्यर्थं, नाम नाशस्य नाशार्थं मया भगवान् प्रार्थ्यते। अधुना सम्प्रति भगवतः नाशः अस्ति चेत्, यदि तस्यैव नाशः अस्ति चेत् सः मां कथं नाशात्, अस्य देहनाशात् पालयितुं शक्नोति। अतः अनन्तम् अजम् अव्ययम्, अजः न जायते इति अजः, यस्य जन्म एव नास्ति तादृशः भगवान्। अव्ययं नाशरहितः सः भगवान्, तस्य जन्म नास्ति, मृत्युः नास्ति, नाशोऽपि नास्ति। केवलं नाशः नास्ति इति न, तस्य देहतः, गुणतः, कालतः येन केनापि विधेन भगवतः नाश एव नास्ति। अतः सः अव्ययः, अत एव विष्णुसहस्रस्य नाम्नि श्रूयते अव्ययः इति। तादृशम् अव्ययं केशवः शिवस्य, रुद्रदेवस्य, महरुद्रदेवस्य, चतुर्मुखब्रह्मणे च, यस्य अनुग्रहमात्रेण चतुर्मुखब्रह्मा रुद्रश्च जीवयन्ति, तेषां स्वकार्याणि कर्तुं शक्नुवन्ति। तादृशभगवन्तं प्रपन्नोऽस्मि। तत्र आयाति, ब्रह्मा कथयति, यदा ऋषिः ब्रह्मलोकं यः दुर्वासः ब्रह्मलोकं गत्वा पृष्ठतः सुदर्शनं धावति मां मारयितुं, कृपया मां रक्षयतु इति यदा सः प्रार्थयति, ब्रह्मा कथयति, अहं भवो दक्षभृगुप्रधानाः प्रजेश भूतेश सुरेश मुख्याः वयं सर्वे यन्नियमोपपन्नाः मूर्धार्पितं लोकहितं वहामः। साक्षात् स्रष्टा प्रजापतिर्वेदाः, शृण्मः किल, स्रष्टा सः अस्य जगतः, सर्वस्यापि जगतः स्रष्टा सः ब्रह्मा। तेन उच्यते, अहं भवः दक्षभृगुप्रधानाः प्रजेश भूतेश सुरेश मुख्याः सर्वे वयं यन्नियमोपपन्नाः मूर्धार्पितं लोकहितं वहामः। अस्माभिः यद् लोककार्यं क्रियते, लोकस्य सृष्टिः मया क्रियते, प्रलयं रुद्रेण क्रियते, किं चिन्तयति त्वम्? अस्माभिः अस्माकं स्वशक्त्या क्रियते इति वा? नैव, नहि। वयं किमपि कर्तुं न शक्नुमः। वयं केवलं मूर्धार्पितं लोकहितं वहामः। भगवतः मूर्धनि, भगवतः पादयोः अस्माकं मूर्ध्यार्पितं सर्वाण्यपि कार्याणि वयं कुर्मः। वयं न स्वतन्त्राः, सैव स्वतन्त्रः इति आनन्दतीर्थभगवत्पादानां सिद्धान्तं स्पष्टं कथयति, श्रूयते वेङ्कटेशपुराणे। एवमेव तस्य एवम् इतोपि स्तुतिः अस्ति, शङ्खचक्रधरं देवं छन्नरूपिणमव्ययम् अधोक्षुजं प्रपन्नोऽस्मि, किं मे मृत्युः करिष्यति। मृत्युः किमपि कर्तुं न शक्नोति। अहं शङ्खचक्रधरं देवं छन्नरूपिणमव्ययम्। छन्नरूपम् इत्युक्ते सः भगवान् सर्वत्र व्याप्तः इत्यर्थः। सः मार्कण्डेयः भगवतः व्याप्तोपासनां करोति। उदाहरणार्थं भगवान् एकत्रैव अस्ति, अस्माकं शालिग्रामे एव अस्ति, अस्माकं प्रतिमायामेव अस्ति, अस्मासु एव अस्ति, एकत्रैव अस्ति चेत् सः भगवान् अन्यत्र न भवति। तर्हि मां
अत्र रक्षयति, अत्र दूताः आगताः, सः भगवान् अपि अस्ति, अतः माम् एतेभ्यः यमदूतेभ्यः इतोपि मृत्योः सः मां रक्षयति। परन्तु यदि अहं स्वराज्यं गच्छामि अरण्यात्, तर्हि सः मां कथं वा रक्षयितुं शक्नोति? एवं नास्ति, सः छिन्नरूपी सर्वत्र विद्यमानः विभुः इति एनमपि भगवतः गुणम् अस्मभ्यः उपदिशति इति। अत्र एकः विषयः द्रष्टव्यः, केवलं मार्कण्डेयः यः अस्ति तेन अधुना वेदव्यासैः अस्माकं कृते एकः महान् वेदव्यासेन अस्मभ्यः महदुपकारः कृतः अस्ति। सः पुराणानाम् 18 पुराणानां पञ्चमो वेदः, वेदादपि परं मन्ये महाभारतमुत्तमं, तदृशं महाभारतं च वेदव्यासः, साक्षात् भगवान् वेदव्यासः अस्माकं कृते उपदिष्टवान्। नो चेत् अस्माभिः किमपि ज्ञातुं वा कर्तुं वा आध्यात्मिके वा लौकिके वा यतं कथञ्चित् धार्मिकमार्गे वा वैदिकमार्गे वा प्रवृत्तिः न स्यात् तेन विना। अत्र एते सर्वे विषयाः चरित्राः अस्माभिः श्रूयन्ते। इतिहासाः एवं भक्ताः एवम् आसन्, भागवताः एवम् आसन्, भगवान् एवं मां रक्षयति इति सर्वमपि पुराणेषु तत्र श्रूयन्ते वाक्यानि। परन्तु एतानि श्रुत्वा मया किं करणीयं, मम किं प्रयोजनम्? अस्तु, सम्यक् मार्कण्डेयः अस्ति, तेन एवं प्रार्थना कृता, भगवान् रक्ष, मम किं? तेन मम किं प्रयोजनमनुद्दिश्य न मन्दोऽपि प्रवर्तते। मम किं प्रयोजनम् इति सर्वेषां मानुषबुद्धिः तादृशी एव अवश्यमायाति। तेषाम् उल्लेखः एव एवम् अपमृत्युः यदा आगता मार्कण्डेयस्य, तदानीं तेन किं कृतं तद्दृष्ट्वा तेन भवन्तः अपि एवम् आचरन्तु, एवं जानन्तु, भगवन्तं प्रार्थयन्तु। यदा श्रीपादाः परमपूज्याः अनन्तश्रीकालयुक्ताः यदा ते अस्मभ्यः उपदिशन्ति नरसिंह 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 इति प्रार्थयन्तु, विठ्ठल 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 इति भजन्तु इति, अत्र ततः पृष्ठतः बहु शास्त्रीयचिन्तनमस्ति। कृष्णेन किं क्रियते? सर्वत्रापि गत्वा चौर्यं क्रियते। कृष्णः चोरः इति श्रूयते अस्माकं भागवते। परन्तु कृष्णः चोरो वा? चौर्यं नाम किं? यद् वस्तुः अस्माकं नास्ति, अन्यस्य अस्ति, तद् गुप्ततया गोप्येन यदि गत्वा तत् स्वीकुर्मः, तत् कार्यं तत् कृत्यं चौर्यम् इति कथ्यते। परन्तु भगवतः किं नास्ति? सर्वं भगवतः एव वस्तु। यदि वयम् अत एव यत्किञ्चित् खादामः, यत्किञ्चित् पिबामः, एकादश्यां नास्ति, हरिवासरे नास्ति, अन्यदिनेषु यत् खादामः, यत् पिबामः, यद्यत् कुर्मः, तत्सर्वं किमर्थं भगवते अर्पणीयं? भगवदर्पणं कृत्वैव किमर्थम् अस्माभिः स्वीकरणीयम् इत्युक्ते सर्वं भगवतः एव। अतः तस्मै समर्प्य तद्वयं प्रयुञ्जामहे। तवोत्तिष्ठस्त्रगन्धवासोऽलङ्कारचर्चिताः उत्तिष्ठभोचिनो दासाः तव मायां जयेमहि इति श्रूयते। तदानीम् एकं कृष्णामृतमहार्णवे श्रूयते। नारायणो नाम नरो नराणां प्रसिद्धचोरः कथितः पृथिव्याम् अनेकजन्मार्जितपापसञ्चयं हरत्यशेषस्मृतमात्य एव। किमर्थं भगवतः नामस्मरणं क्रियते किल? अस्माभिः नरसिंह कृष्ण विठ्ठल अच्युत अनन्त गोविन्द इति। तेन किं भवति? अस्माकं पापस्य, अस्माकं रोगस्य सर्वस्यापि मूलकारणं पापः, मूलकारणं पापम् अस्ति। यदा भगवन्तं स्मरामः, सः किं करोति? अस्माकं सर्वाण्यपि पापानि चोरयति। अत एव किमर्थं भागवते कृष्णः चोरः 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 इत्युक्ते सः भगवान्, तस्य सर्वं भगवतः एव। परन्तु भगवतः एकं नास्ति। किं नास्ति? भगवतः दोषः नास्ति, भगवतः पापं नास्ति। पापम् अस्माकमेव पापमस्ति। भगवतः कदापि पापस्य लेपोऽपि नास्ति। अतः पापं भगवतः न। यदा वयं कृष्ण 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 इति
तं परमात्मानं स्मरामः तदानीं सः परमात्मा आगत्य अनेकजन्मार्जितपापसञ्चयं हरत्यशेषं स्मृतमात्र एव। यदा वयं भगवन्तं स्मरामः तदानीं सः भगवान् स्मृतमात्र एव कृष्ण कृष्ण कृष्णेति तस्य स्मरणमात्रेणैव अस्माकं सकलमपि पापं न तु एकघण्टार्जितम् एकदिनार्जितम् एकजन्मार्जितम् अनेकजन्मार्जितपापानि यानि विद्यन्ते पापस्य राशिः या अस्ति तां सम्पूर्णं सः भस्मीकरोति नाशयति चोरयति। अतः सः कृष्णः प्रसिद्धचोरो जातः इति उच्यते। वयं सर्वेपि एकस्मिन् अर्थे परीक्षिताः स्मः। वयं परीक्षिताः। परीक्षित् कः? यस्मै श्रीमद्भागवतं शुकाचार्येण मुखकमलेन उपदिष्टमस्ति सः परीक्षितः। वयं कथं परीक्षिताः? अस्माकं सर्वेषामपि एका परीक्षा अस्ति भगवता दीयमाना। अत्र अग्रे नरसिंहपुराणेपि श्रूयते, तदानीं वदामि। नरसिंहपुराणे सर्वेपि किङ्कराः यदा यमस्य निकटे गत्वा यमं पृच्छन्ति, के ते किमर्थम् अस्मान् दापितवन्तः ताडितवन्तः, किमर्थं ते सर्वेपि दूताः, ते के? तदानीम् उच्यते ते सर्वेपि विष्णुदूताः, ते सर्वेपि भगवतः दूताः। ते दूताः यत्र यत्र भगवतः नाम श्रूयते ये ये भगवद्भक्ताः तान् रक्षयितुं ते सर्वेपि आगमिष्यन्ति। ते सर्वेपि यदा आगताः तदानीम् उच्यते इति तेन जितो मृत्युः मार्कण्डेयेन धीमता प्रसन्ने पुण्डरीकाक्षे निहरेण अस्ति दुर्लभम् इत्युक्त्वा नृसिंहः इति प्रसन्नः चेत् जगति किमपि दुर्बलम् इत्येव नास्ति, सर्वेपि सुलभाः एव, सर्वाण्यपि कृत्यानि सुलभान्येव। तदानीं कथयति यमः कथयति, यदा किङ्कराः पृच्छन्ति तदानीं यमेन उच्यते नारायणं परं विप्रं कस्तं वीक्षितुमुत्सहे युष्माभिश्च महापापैः मार्कण्डेयं हरिप्रियं। ये भगवद्भक्ताः यमः यमकिङ्करेभ्यः स्वकिङ्करेभ्यः उच्यते, ये भगवद्भक्ताः ये भगवति भक्तिं कुर्वन्ति, ये भगवतज्ञायिनः तत्त्वज्ञायिनः ये विद्यन्ते लोके, तेषां पुरतः किं कोपेन क्रुद्धनेत्राभ्यामपि द्रष्टुं यूयं न शक्नुत। भवतां शक्तिः नास्ति, भवन्तः तान् द्रष्टुं न शक्नुवन्ति कोपेनापि। ये ये भगवद्भक्ताः ये भगवत्प्रियाः तान् भवन्तः नाशयितुं किं तान् यमलोकं प्रति आनेतुं किं भवन्तः तान् द्रष्टुमपि न शक्नुवन्ति। युष्माभिर्न गन्तव्यं युष्माभिर्न द्रष्टव्यम् इति यमः यमकिङ्करान् प्रशास्ते। तदनन्तरं यमः सर्वेभ्यः यमकिङ्करेभ्यः एवं तस्य उपदेशं दत्वा सः कथयति वयं सर्वेपि नरकं गच्छामः एकवारम् इति। तस्य मनसि किञ्चिदस्ति, मया उपदेशः करणीयः भगवतः विषये इति। सः नरकं प्रति गच्छति। नरकं गत्वा अरे भवन्तः सर्वेपि विद्यन्ते किल अत्र आगताः, किमर्थं नरकं प्रत्यागताः? किं भगवान् कदापि भवद्भिः न स्मृतः वा? किं त्वया नार्चितो देवः केशवक्लेशनाशनः उदकेनाप्यलाभेतु द्रव्याणां पूजितप्रभुः। किं भवद्भिः सः नरसिंहः कदापि न पूजितो वा? भगवतः पूजनार्थं मन्यते धनं नास्ति, सुवर्णं नास्ति, रजतं नास्ति, किमपि मास्तु, उदकं न लब्धं, किं जलमपि न लब्धं वा भगवन्तं पूजयितुं? सः नरसिंहः यः अस्ति केशवक्लेशनाशनः, भगवन्तं भक्त्या पूजयन्ति सः सर्वेभ्यः क्लेशेभ्यः विमुक्तिं दास्यति। किं पापेभ्यः विमुक्तिः, दुःखेन विमुक्तिः किं? सः मोक्षमेव, अस्मिन् जरामरणसंसारात् एव सः मोक्षं ददाति। तादृशः नृहरिः भवद्भिः न पूजितः वा? नरसिंहोर्षिकेशः पुण्डरीकनिभेक्षणः स्मरणान् मुक्तिदो नॄणां सत्त्वा किं न पूजितः, सत्त्वया किं न पूजितः? सः भगवान् किमर्थं त्वया न पूजितः? तस्य स्मरणमात्रेण सः मोक्षमेव ददाति। तादृशः भक्तवत्सलः भवद्भिः न पूजितो वा इति यमः पृच्छति। तदनन्तरं सर्वेपि अस्तु अधुना किमपि न जातं,
कृष्ण कृष्ण नहरि केशव नरसिंह वेङ्कटेश इति भगवतः नामस्मरणं कुर्वन्तु इति नरके लोके सः यमः ये पापिनः आगताः सर्वेपि योग्याः एव वस्तुतः ये आगताः नरके तान् सर्वान्नपि तेषां मुखेन भगवतः नामस्मरणं कारयति। हे कृष्ण कृष्ण मधुसूदन माधवेति गोविन्द गोकुला सर्वभगवन्तं विविधैः नामैः सर्वेपि नामस्मरणं कुर्वन्ति। कदापि न जातम् एवं सर्वेपि विष्णुदूताः नरकं प्रत्यागत्य तान् सर्वान्नपि नरके विद्यमानान् सर्वान्नपि ये दुःखसमुद्रे अन्तःस्थितान् नीत्वा स्वर्गं प्रति गापयन्ति। स्वर्गं नयन्ति ते स्वयम् आगत्य। तद्भगवतः नाम्नः माहात्म्यं नहरिनाम्नः एतत् महत्त्वमस्ति। यः उक्तमासीत् वयं सर्वेपि परीक्षिताः इति मया उक्तमासीत्। वयं कदा परीक्षिताः इत्युक्ते वयं सर्वेपि एवमेव नरकं प्रति गत्वा बहु पीडामनुभूत्य अहं सर्वदा संसारे भगवतः नामस्मरणमेव करोमि, पापकार्यं कदापि न करोमि, अहं सर्वदा भगवन्तमेव स्मरामि, परोपकारं करोमि, मम वर्णाश्रमोचितकर्मानुष्ठानमेव करोमि इति बहु प्रतिज्ञाः कृताः। ताः सर्वे तत्रैव त्यक्त्वापि आगताः। पुनः मातुर्गर्भं प्रति प्रविष्टवन्तः। मातृगर्भेपि गर्भस्तुतिः अस्माभिः अपि कृता अस्ति। यथा भागवते उच्यते अस्माभिः अपि गर्भे स्तुतिः कृता भगवतः। वयं कदापि पापकार्यं न कुर्मः, भगवतः पूजायामेव व्रताः भवेम, भागवतानां सेवायामेव व्रताः भवेम इति अस्माभिः बह्व्यः प्रतिज्ञाः भगवतः पुरतः कृताः वर्तन्ते। तथापि ताः सर्वाः अपि अस्माभिः त्यक्त्वा यदा जगत्प्रति पञ्चभूतानां सम्पर्को यदा जातः, यदा मातुः ऊरौ सर्वेपि सुप्ताः, तेन सुखेन सर्वं विस्मृत्य यथेच्छं जीवनं कुर्वन्तः स्मः। अधुना भगवान् अस्मान् परीक्षयति। तदानीं त्वया बह्व्यः प्रतिज्ञाः प्रोक्ताः, अधुना कुरु पश्यामि किं करोषि इति सः भगवान् अस्मान् परीक्षयति। अतः वयं परीक्षिताः भगवता। तर्हि शुकाचार्यः कः अस्मान् उद्धरति? यथा परीक्षितस्य त्वया एतावद्दिन 7 दिनानन्तरं तव मृत्युः यदि उक्ते सति, तेन ब्राह्मणे ज्ञाते सति, तस्य शुकाचार्यः आगतः, सः उपदिष्टवान्। तर्हि अस्माकं शुकाचार्यः कः? अस्माकं शुकाचार्यः रुद्रामिसम्बोधकः शुकाचार्यः मनोनियामकः, परमविरक्तः, परमभक्तिमान् सः। यथा तस्य परीक्षितस्य कृते यथा शुकाचार्यः एकः लब्धः, अस्माकं सर्वेषामपि जगद्गुरवः परमपूज्याः सत्याग्नितः श्रीमच्चरणाः अस्माकं कृतेपि लब्धाः। ते एव अस्माकं शुकाचार्याः, ये अस्मान् उद्दिश्य नरसिंह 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 इति नामस्मरणं कारयित्वा अस्मान् उद्धरन्ति। वयं सर्वे भगवता परीक्षिताः विद्यन्ते। अतः अस्याः परीक्षायाः उद्धर्तुं ते एव शक्नुवन्ति। अतः तेभ्यः शरणं गच्छामः। तैः यथा उच्यते तदा नरसिंहस्य नामस्मरणं कुर्मः। नामसङ्कीर्तनयागे वयमपि एकं भागं गृह्णीमः। इतोपि नरसिंहः इति शब्दस्य नराः वयं सर्वेपि नराः। सिंहः इत्युक्ते यः हिंसयति तस्यैव सिंहः इति नाम। हिंसायामि धातुः, यः हिंसयति तस्यैव सिंहः इति नाम। अधुना नरसिंहः एव अस्मान् नरान् सः सिंहः भगवान् हिंसयति। किमर्थं? पापं कृतम् अस्माभिः, अतः सः अस्मान् हिंसयति। परन्तु सः भक्तवत्सलः, भक्तापराधसहिष्णुः। तं भक्तापराधसहिष्णुं यदा भक्त्या प्रार्थयामः सः अवश्यम् अस्मान् उद्धरति। अत एव नरसिंहः नराणां सिंहः मा भूत्। प्रार्थयामः भगवन्तं, त्वं नराणां सिंहो मा भूः। तर्हि नरेषु विद्यमानपापानां, नरे विद्यमानकलेः, नरेषु विद्यमानकुबुद्धेः सिंहो भव। तान् हिंसयतु, अस्मान् मा हिंसय। ये अस्मासु विद्यमान या कुबुद्धिः अस्ति, अस्मासु विद्यमान ये दोषाः सन्ति तान् हिंसयतु इति सर्वेपि नरसिंह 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 इति तद् नरसिंहं प्रार्थयामः। तत्र उच्यते नृसिंहस्य विषये भगवतः किं
भगवतः तादृशम् उपकारं किं क्रियते इत्युक्ते भगवता भगवद्भक्ताः यदा एकवारं भगवतः भक्ताः भवामः, भगवतः दासाः भवामः, सः कथमस्मान् पालयति, सः कथमस्मान् रक्षयति इत्युक्ते कदाचित् अमृतमपि विषं भवति, विषमप्यमृतं भवेत्। कथं भवति विषमप्यमृतम् अमृतं विषं नावगम्यते। सः प्रह्लादवरदः वीरसिंहः यदा हिरण्यकशिपुना बहु कुप्रयत्नानि कृतानि प्रह्लादं मारयितुं, परन्तु सः कीदृशभागवतोत्तमः, तस्मै विषं दत्तं, विषपानं कर्तुम् आदिष्टं। सः विषं स्वीकृत्य भक्त्या नरसिंहं स्तुत्वा यदा पिबति तद्विषमपि अमृतं भवेत्। विषमप्यमृतं जातं। यदा प्रह्लादेन विषपानं कृतं तद्विषमपि अमृतं जातं नृहरेः अनुग्रहेण। राहुनापि अमृतपानं कृतं, तथापि भगवता तद्विषमेव जातं तस्य कृते, तस्य उपरि विषमेव जातं तस्य दैत्यस्य। भगवता सुदर्शनचक्रेण तस्य खण्डपर्यन्तं घातितमस्ति, अतः तद् विषमेव तस्य कृते। एवं यदा भगवन्तः भक्ताः भवेम तेन भगवान् अस्मान् अवश्यं रक्षयति। प्रह्लादस्य उपरि बहु मारयितुं बहु कुप्रयत्नाः कृताः, तथापि तस्य भगवतः किमपि न जातं, तस्य प्रह्लादस्य किमपि न जातं। सर्वदा प्रह्लादः एव। कथं सः प्रह्लादः इत्युक्ते प्रकृष्ट आह्लादः यस्मिन् सः प्रह्लादः, तस्य भगवन्तम् आह्लादयति, भगवन्तं प्रार्थयति, भगवतः स्तोत्रं करोति। अतः सर्वदा भगवच्चिन्तने सः सर्वदा आह्लादः, प्राह्लादः एव सः प्रह्लादः। अस्माकम् अपि अधुना बहु धैर्यं, मनो आह्लादता च अपेक्षते। किमर्थमपेक्षते? अस्मिन् यत्काले सूक्ष्मकृमिः सर्वेषामपि नाशनं कर्तुं यतते, तत् कृमेः निकटे अपि अस्माकम् आह्लादः अपेक्षितः, मन आह्लादता अपि अपेक्षिता। तेनैव अस्माकं रक्षणं भविष्यति। अत एव भागवते उच्यते, बहुत्र उच्यते, भगवति विश्वासं कुर्वन्तु, भगवान् एव रक्षयति इति यः विश्वासः अस्ति, अवश्यं तद्विश्वासं दृष्ट्वा भगवान् अस्मान् अवश्यं रक्षयति। उच्यते किल, उदयरपि सहस्रद्योजितं वृक्षवीक्षं प्रलयजलधिनादं कल्पकृद्वह्निवक्त्रं सुरपतिरिपुवक्षस्थेदरक्तोक्षिताङ्गं प्रणतभयहरं तं नारसिंहं नमामीति श्रीगुरुपण्डिताचार्याः तेषां नरसिंहस्तुतौ नरसिंहं नमन्ति। कीदृशः नरसिंहः? उदयरपि सहस्रद्योजितं वृक्षवीक्षं। यदा माद्याह्निकसन्ध्यावन्दनं कुर्मः तदानीम् एकः एव सूर्यः, तमेव द्रष्टुं न शक्नुमः, परन्तु सः नरसिंहः सहस्रसूर्याः यदि एककाले उदयन्ति चेत् कियान् प्रकाशः भवेत्, तावान् प्रकाशः अस्ति नरसिंहे, अनन्तसूर्यप्रकाशः अस्ति नरसिंहे। प्रलयजलधिनादं कल्पकृद्वह्निवक्त्रं। सः प्रलयकालम् इत्युक्ते स्मर्यते, यदा ब्रह्मा एव स्वयं कथयति तस्मिन् विषये, अहं भवो दक्षभुकुप्रदानाः इति प्रायमय श्लोकः उक्तः। प्रलयकाले किं करोति नरसिंहः इत्युक्ते सर्वान्नपि नाशयति। इतोपि विशिष्य अष्ट दिक्पालकाः ये विद्यन्ते, ब्रह्मा रुद्र इत्यादयः, तान् सर्वान्नपि तैः सह क्रीडां कुर्वन् नाशयति, प्रीत्या नाशयति। ब्रह्मचर्मं शिरः पट्टि, ब्रह्मणः चर्मं कर्तयित्वा शिरसि बन्धयति। शिरसि बद्ध्वा सः यः नटराजः रुद्रः वृत्तावसाने नटराजराजो निनाददक्खां नवपञ्चवारम् उद्धर्तु कामः सनकाय सिद्धान् निदद्विमर्शे शिवसूत्रजालं शृण्मः। सः नाट्ये बहुप्रसिद्धः शिवः, तस्य शिरच्छेदनं कृत्वा पादे पादाभरणं कारयित्वा नाट्यं करोति नरसिंहः। नाट्यं करोति आनन्देन, नर्तयति, सर्वेषां शिरः कर्तयित्वा सः नर्तयति नरसिंहः। तादृशः नरसिंहः किं यः स्रष्टा, यः जगतः
सृष्टिं करोति, यः जगतः नाशं प्रलयं करोति, तादृशान्नेव यः मारयितुं शक्नोति, मारयति च, परन्तु तस्य कदापि नाशः एव कदापि नास्ति, तादृशः नरसिंहः एनम् अनुकृमिं नाशयितुं न शक्नोति वा? करोनाख्याम् अनुकृमिं नाशयितुम् अवश्यं पारयति, अवश्यम् अस्मान् रक्षयति। वयं सर्वेपि भगवन्तं शरणं गच्छामः, भगवन्तं प्रार्थयामः, नहरेः चरित्रां च प्रतिदिनं नरसिंहस्य नामस्मरणं कुर्मः, तं नरसिंहं भक्त्या प्रार्थयामः, श्रीपादैः उपदिष्टरीत्या भगवतः अनुग्रहं प्राप्नुमः। मया यद्यदुक्तम् अनेन अल्पमतिना यद्यदुक्तं तत्सर्वेपि गुरूणाम् अनुग्रहेण, यत्किञ्चित् यदि अस्मिन् गुणः अस्ति तद् गुरूणाम् आशीर्वादबलेन। दोषाः बहवः दोषाः विद्यन्ते, ये सर्वेपि मम पापजाः, मम पापेन उत्पन्नाः। अतः एवमुक्त्वा एनं भगवतः यथामति नहरिकथायाः नहरिमाहात्म्यस्य चिन्तनं गुरुवन्तर्गत भारतीयरमणमुख्यप्राणामन्तर्गत तं लक्ष्मीनरसिंहाय सर्वेपि समर्पयामः, तं प्रतिदिनं प्रार्थयामः, भक्त्या तस्य नामस्मरणं कुर्मः, अर्थानुसन्धानपूर्वकं तं स्मरामः। सः भगवान् एव रक्षयति, सः भगवान् एव रक्षकः, स एव अस्माकं प्रभुः, मम स्वामी हरिर्नित्यं सर्वस्य प्रभुरेव च। अनेन भावेत् पुण्यं तदाप्नोति गुरुर्मम। यः सर्वगुणसम्पूर्णः सर्वदोषविवर्जितः प्रियतां प्रीतये बालं विष्णुर्मे परमः सुहृत्। श्रीकृष्णार्पणमस्तु।